प्रिय छात्राः नमस्कारः। तृतीय कक्षायाः पर्यावरण विज्ञानस्य अनुशिक्षणे भवतां हार्दं स्वागतम्। अद्य वयं प्रथमं पाठं पठामः। पाठस्य नाम अस्ति प्रतिशाखं प्रति तडागम् इति। अस्मिन् पाठे एका बालिका अस्ति। बालिकायाः नाम पूर्णिमा इति। पूर्णिमा मातरं वदति, मातः अद्य मां विद्यालयं प्रेषयतु। दिनद्वयं गृहे उपविश्य जामिता जाता इति पूर्णिमा अवदत्। माता उत्तरं दत्तवती, त्वम् इदानीमपि ज्वरपीडिता असि, अतः बहिः गत्वा खट्वायां विश्रान्तिं कुरु। खट्वायां विश्रान्तिं कुर्वती पूर्णिमा शयितवती। सहसा तस्याः मुखे उपरिष्टात् किमपि पतितम्। सा ससंभ्रमेण उत्थाय हस्तेन कपोलं स्पृष्टवती। धिक्, एषा कस्य कुचेष्टा अस्ति? कपोतस्य अथवा काकस्य? काकस्य एव प्रतिभाति। अधुना पूर्णिमा वृक्षे अनेकान् जन्तून् दृष्टवती। वृक्षस्य उपरि के जन्तवः दृश्यमानाः सन्ति? चटकः, काकः, वानरः, कपोतः, शुकः, पिपीलिकाः, चिक्रोडः, पतङ्गः। यदा पूर्णिमायाः मुखस्य उपरि खगविष्ठा पतति तदा सा उत्थाय एकं पत्रम् उन्नीय मुखं मार्जितवती। अतः सा चिन्तितवती यत् पुरतः तडागे मुखं प्रक्षालयामि इति। पूर्णिमा तडागे कान् जन्तून् दृष्टवती? तडागे अजा अस्ति, कच्छपः अस्ति, महिषी अपि अस्ति, बकः अस्ति, मण्डूकः अस्ति, सारसः। तडागे ये जन्तवः सन्ति तेषाम् अभिनयं कुर्मः। कः जन्तुः कां क्रियां करोति? जन्तूनां विभिन्नध्वनीन् अपि मुखात् निष्कासयामः। अजा कथं ध्वनिं करोति? मै। बकः, भवन्तः अपि बहून् जन्तून् दृष्टवन्तः स्युः। तेषु के जन्तवः उड्डयन्ते? चटकः, काकः, शेनपक्षी, के जन्तवः विसर्पन्ति? गृहगोधिका, सर्पः, शतपदी, के जन्तवः चलन्ति? गजः, अजः, शृगालः। के जन्तवः उत्प्लवन्ति? मण्डूकः,
कंगारुः शशकः पक्षयुक्ताः सन्ति मयूरः जतुका चित्रपतंगः पादयुक्ताः सन्ति हरिणः शृगालः सिंहः पुच्छयुक्ताः सन्ति इति धेनुः वानरः पूषकः इत्यादयः जन्तवः विभिन्नस्थानेषु निवसन्ति केचन वृक्षे निवसन्ति केचन जले केचन भूमौ केचन च भूमेः अधः निवसन्ति केचन तु अस्माकं गृहेषु अपि निवसन्ति अत्र प्रदत्तानि चित्राणि पश्यन्तु एतेषु ये जन्तवः गृहेषु न निवसन्ति तान् रञ्जयन्तु अत्र पश्यामः के न निवसन्ति अश्वः वरटः शेनः हंसः गजः ये जन्तवः गृहेषु न निवसन्ति अत्र केषाञ्चित् जन्तूनां चित्राणि अपूर्णानि सन्ति चित्राणि पूरयित्वा तेषां नामानि अधः लिखामः शुनकः मीनः तैलपः इदानीम् अङ्गुलीनां चमत्कारः कथं भवति इति पश्यामः एतत् चित्रं पश्यामः चित्रं दृष्ट्वा वदन्तु कानि चिह्नानि अङ्गुलीनां सन्ति कानि च अङ्गुष्ठस्य चित्रे अङ्गुलीद्वारा किं निर्मितमस्ति अङ्गुलीद्वारा मयूरस्य निर्माणं कृतम् अङ्गुष्ठेन किं कृतम् अङ्गुष्ठेन कुक्कुरस्य चित्रं निर्मितम् मध्यमया अङ्गुल्या पतङ्गस्य चित्रं निर्मितम् अङ्गुष्ठेन गर्दभस्य चित्रं निर्मितम् अत्र शुकस्य चित्रे तस्य उदरम् अङ्गुष्ठेन निर्मितम् शुकस्य पुच्छं कनिष्ठिकया निर्मितम् मित्राणि कस्यचित् वृक्षस्य अधः कञ्चित् कालम् उपविश्य सावधानं पश्यामः वृक्षे तस्य पार्श्वे च के जन्तवः सन्ति इति शाखासु के जन्तवः सन्ति शुकः चटकः कपोतः पत्रेषु के उपविशन्ति वर्षाभूः शतपदी शलभः काण्डे के जन्तवः भवन्ति पिपीलिकाः
शम्भुकः पूर्णनाभः भूमौ के भवन्ति कुक्कुरः अजः हरिणः अधुना वृक्षाणां समीपे के जन्तवः भवन्ति पश्यामः सर्पः चिक्रोडः शशः लघु जन्तुतः बृहत् जन्तुपर्यन्तं क्रमशः लिखामः पिपीलिका ऊर्णनाभः वर्षाभूः शलभः शतपदी शम्भुकः चटकः चिक्रोडः शुकः कपोतः शशः सर्पः कुक्कुरः अजः मृगः मित्राणि एषः पाठः अत्रैव समाप्तः अग्रिमे पाठे पुनः मेलिष्यामः धन्यवादः।